सुमुखमहागणाधिपतिमावाहयामि स्थापयामि पूजयामि असुनीदेव नरस्मात् चक्षुः पुनः प्राणघनो देवगं पश्यामि सूर्यवचनं तमो देवयान स्वस्ति अमृतं वै प्राणामृतमाम प्राणानि वेदास्थानमुपहैने स्वामिनि सर्व जगन्नाथ यावत् पूजावसानगो तावत्त्वं प्रीतिभावेन बिम्बेस्मिन् सन्निधिं कुरु स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु ध्यायामि ध्यानो तां बीजापुरगदेक्षकां गुरुजाचक्रां विभाजोत्तरः गृहग्रसविशालरत्नगणः प्रोज्जत्करां भोरः ध्येयवल्लभया सपद्मकरया शिष्टोज्वलध्वजया विश्वात्पत्तिविपत्तिसंस्थितिकरो विघ्नेश इष्टार्थदः महागणाधिपते नमः महाध्यान ध्यायामि ध्यानो आवाहनार्थे अक्षताः समर्पयामि महागणाधिपते नमः आसनार्थे अक्षताः समर्पयामि महागणाधिपते नमः पादयोः पाद्यं समर्पयामि महागणाधिपते नमः हस्तयोः अर्घ्यं समर्पयामि महागणाधिपते नमः मुखे शुद्ध आचमनं समर्पयामि उपचारिकस्नानम् आपोहिष्ठामयोभुवस्थानमूर्जे दधातुना महेरणाय चक्षते व्यवश्वतमोरहस्तस्य भागेरिहनः यतीरेव मातरः तस्मा अरङ्गमामवये शिक्षजाय जिन्वथा आपो जनयता जनः ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः श्रीरङ्गैः स्तुष्ट्वागमनस्तनोभिः विषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूजा विश्ववेदाः स्वस्ति न साक्षोरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शांति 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 ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यमृतं लक्ष्मी सत्यमक्ष्मीव त्वमामव वक्तारं सर्वदारं दातारं धातारं वानुजानं शवशादाद अवपरस्तादवत्रातादव दक्षिणातादव चोद्भ्रातादव अधराता सर्वमां पाहि पाहि त्वं वामये स्वञ्चिन्मयः त्वमानन्दमयः ब्रह्ममयः त्वं सच्चिदानन्दादिति योजि त्वं प्रत्यक्षं ब्रह्मादि ज्ञानमय विज्ञानमय सर्वं जगति तन्नो त्वजायते सर्वं जगति तन्नो त्वस्तिष्ठति सर्वं जगति तन्त्वैने वैशति सर्वं जगति तन्त्वयि प्रच्छेदे ब्रह्मोमि रापो नलो नीलो नवहातं चत्वारि वाक् पदाकितं गुणत्रयादि दहातं देहत्रयादि दहातं कालत्रयादि दहातं मूलाधारस्य नित्यत्वं शक्तित्रयात्मकः त्वां